अतो धर्माणि धारेण दीर्घानागानद्योगरेन्द्री विष्णुपदानि जातेनायु प्रमाणेन पुण्यं पुण्यां दीर्घमायुरस्तु। भो देवाः भो ब्राह्मणा मह्यं सा कुटुम्बिने महाजना नमः कुर्वाणाय आशीर्वचनावेद्यमानाय मध्य क्रियमाणस्य पुण्यावाचनो ब्राह्मण द्वारा पुण्यां कल्याणं वृद्धिं स्वस्तिं श्रीः अस्तमिति भवन्तो ब्रुवन्तो अस्तु पुण्यानाम् अस्तु कल्याणं कर्मरञ्जताम् आयुष्मते स्वस्ति अस्तुश्रीः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते। अनेन यथा शक्ति यथा भक्ति पूजनेन वरुणा सांगा सपरिवार प्रियंता